रुद्रमृत्युञ्जयस्तोत्रम्। आनन्दभैरव उवाच। श्रुतं च साधनं पुण्यं महारुद्रस्य सुन्दरी मणिपूरे प्रकाशं च कथितं ज्ञाननिर्णयम्। अकस्मात् सिद्धिसम्पत्तिं नुतिं वद महाप्रियां यस्य श्रवणमात्रेण पाठेन योगिनी वशम्। श्री आनन्दभैरवी उवाच। परमानन्ददेवेश योगानामधिपप्रभो स्तोत्रं रुद्रस्य वक्ष्यामि सारात् सारं परात्परम्। यज्ञात्वा योगिनः सर्वे षट्चक्रपरिभेदकाः आकाशगामिनः सर्वे स्वर्गमोक्षाभिलाषुकाः। महादेवसमाः सर्वे देवाश्च स्वर्गभोगिनः। सर्वरक्षाकरं स्तोत्रं ये पठन्ति निरन्तरं ते यान्ति ब्रह्मसदनं सिद्धमुख्या महीतले। ॐ भजामि शम्भुं सुखमोक्षहेतुं रुद्रं महाशक्तिसमाकुलाङ्गं रौद्रात्मकं चारुहिमांशुशेखरं कालं गणेशं सुमुखाय शङ्करम्। मृत्युञ्जयं जीवनरक्षकं परं शिवं परब्रह्मशरीरमङ्गलम्। हिमांशुकोटिच्छविमादधानं भजामि पद्मद्वयमध्यसंस्थितं। सर्वात्मकं कामविनाशमूलं तं चन्द्रचूडं मणिपूरवासिनं। चतुर्भुजं ज्ञानसमुद्रयाढ्यं पाशं मृगाक्षं गुणसूत्रव्याप्तं। धरामयं तेजसमिन्दुकोटिं वायुं जलेशं गगनात्मकं परं। भजामि रुद्रं कुललाकिनीगतं सर्वाङ्गयोगं जयदं सुरेश्वरम्। शुक्रं महाभीमनयं पुराणं प्राणात्मकं व्याधिविनाशमूलं। यज्ञात्मकं कामनिवारणं गुरुं भजामि विश्वेश्वरशङ्करं शिवं। वेदागमानामतिमूलदेशं तदुद्भवं भद्रहितं परापरं। कालान्तकं ब्रह्मसनातनप्रियं भजामि शम्भुं गगनादिरूढं। शिवागमं शब्दमयं विभाकरं भास्वत्प्रचण्डानलविग्रहं ग्रहं। ग्रहस्थितं ज्ञानकरं करालं भजामि शम्भुं प्रकृतीश्वरं हरं। छायाकरं योगकरं सुखेन्द्रं मत्तं महामत्तकुलोत्सवाढ्यं। योगेश्वरं योगकलानिधिं विधिं विधानवक्तारमहं भजामि। हेमाचलालङ्कृतशुद्धवेषं वराभयादाननिदानमूलं। भजामि कान्तं वनमालशोभितं चामूलपद्मामलमालिनं कुलं। स्वयं पुराणं पुरुषेश्वरं गुरुं मिथ्याभयाह्लादविभाविनं भजे। भावप्रियं प्रेमकलाधरं शिवं गिरीश्वरं चारुपदारविन्दं। ध्यानप्रियं ज्ञानगभीरयोगं भाग्यास्पदं भाग्यसमं सुलक्षणं। शूलायुधं शूलविभूषिताङ्गं श्रीशङ्करं मोक्षफलं क्रियं भजे। नमो नमो रुद्रगणेभ्य एवं मृत्युञ्जयेभ्यः कुलचञ्चलेभ्यः। शक्तिप्रियेभ्यो विजयादिभूतये। शिवाय धन्याय नमो नमस्ते। बाह्यं त्रिशूलं वरसूक्ष्मभावं विशालनेत्रं तनुमध्यगामिनं महाविपद्दुःखविनाशबीजं प्रज्ञादयाकान्तिकरं भजामि। पुरान्तकं पूर्णशरीरिणं गुरुं स्मरारिमाद्यं निजतर्कमार्गम् अनादिदेवं दिविदोषघातिनं भजामि पञ्चाक्षरपुण्यसाधनं। दिगम्बरं पद्ममुखं करस्थं स्थितिक्रियायोगनियोजनं भवं भावात्मकं भद्रशरीरिणं शिवं भजामि पञ्चाननमर्कवर्णं। मायामयं पङ्कजदामकोमलं दिग्व्यापिनं दण्डधरं हरेश्वरं त्रिपक्षकं त्र्यक्षरबीजभावं त्रिपद्ममूलं त्रिगुणं भजामि। विद्याधरं वेदविधानकार्यं कायागतं नीतनिनादतोषं नित्यं चतुर्वर्गफलादिमूलं वेदादिसूत्रं प्रणमामि योगं। वेदान्तवेद्यं कुलशास्त्रवेद्यं क्रियामयं योगस्वधर्मदानं भक्तेश्वरं भक्तिपरायणं वरं भक्तं महाबुद्धिकरं भजाम्यहं। गतागतं गम्यमगम्यभावं समुल्लसत्कोटिकलावतंसं भावात्मकं भावमयं सुखासुखं भजामि भर्गं प्रथमारुणप्रभं। बिन्दुस्वरूपं परिवादवादिनं मध्याह्नसूर्यायुतसन्निभं नवं विभूतिदानं निजदानदानं दानात्मकं तं प्रणमामि देवं। कुम्भापहं शत्रुनिकुम्भघातिनं दैत्यारिमीशं कुलकामिनीशं प्रीत्यान्वितं चिन्त्यमचिन्त्यभावं प्रभाकराह्लादमहं भजामि। त्रिमूर्तिमूलाय जयाय शम्भवे हिताय लोकस्य वपुर्धराय नभो भयाच्छिन्नविघातिने पते नमो नमो विश्वशरीरधारिणे। तपः फलाय प्रकृतिग्रहाय गुणात्मने सिद्धिकराय योगिने नमः प्रसिद्धाय दयातुराय वाञ्छाफलोत्साहविवर्धनाय ते। शिवममरमहान्तं पूर्णयोगाश्रयन्तं धरणिधरकराब्जैर्वर्धमानं त्रिसर्गं विषममरणघातममृत्युपूज्यं जनेशं विधिगणपतिसेव्यं पूजये भावयामि। एतत् स्तोत्रं पठेद् विद्वान् मुनिर्योगपरायणः नित्यं जगन्नाथगुरुं भावयित्वा पुनः पुनः। मणिपुरे वायुनिष्ठो नित्यं स्तोत्रं पठेद्यदि जीवन्मुक्तश्च देहान्ते परं निर्वाणमाप्नुयात्। जीवन्मुक्तश्च देहान्ते परं निर्वाणमाप्नुयात्। श्रीरुद्रयामले उत्तरतन्त्रे रुद्रमृत्युञ्जयस्तोत्रं सम्पूर्णम्। श्रीशिवरक्षाय स्तोत्रम्। श्रीगणेशाय नमः। अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः, श्रीसदाशिवो देवता, अनुष्टुप्छन्दः, श्रीसदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषणः। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंघर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्तशरणागतवत्सलः। ऊरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमापुनीयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथादिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीयाज्ञवल्क्यप्रोक्तं शिवरक्षास्तोत्रं सम्पूर्णम्। रुद्रमृत्युञ्जयस्तोत्रम्। आनन्दभैरव उवाच। श्रुतं च साधनं पुण्यं महारुद्रस्य सुन्दरी मणिपूरे प्रकाशं च कथितं ज्ञाननिर्णयम्। अकस्मात् सिद्धिसम्पत्तिं नुतिं वद महाप्रियां यस्य श्रवणमात्रेण पाठेन योगिनी वशम्। श्री आनन्दभैरवी उवाच। परमानन्ददेवेश योगानामधिपप्रभो स्तोत्रं रुद्रस्य वक्ष्यामि सारात् सारं परात्परम्। यज्ञात्वा योगिनः सर्वे षट्चक्रपरिभेदकाः आकाशगामिनः सर्वे स्वर्गमोक्षाभिलाषुकाः। महादेवसमाः सर्वे देवाश्च स्वर्गभोगिनः। सर्वरक्षाकरं स्तोत्रं ये पठन्ति निरन्तरं ते यान्ति ब्रह्मसदनं सिद्धमुख्या महीतले। ॐ भजामि शम्भुं सुखमोक्षहेतुं रुद्रं महाशक्तिसमाकुलाङ्गं रौद्रात्मकं चारुहिमांशुशेखरं कालं गणेशं सुमुखाय शङ्करम्। मृत्युञ्जयं जीवनरक्षकं परं शिवं परब्रह्मशरीरमङ्गलम्। हिमांशुकोटिच्छविमादधानं भजामि पद्मद्वयमध्यसंस्थितम्। सर्वात्मकं कामविनाशमूलं तं चन्द्रचूडं मणिपूरवासिनं। चतुर्भुजं ज्ञानसमुद्रयाढ्यं पाशं मृगाक्षं गुणसूत्रव्याप्तं। धरामयं तेजसमिन्दुकोटिं वायुं जलेशं गगनात्मकं परं। भजामि रुद्रं कुललाकिनीगतं शर्वाङ्गयोगं जयदं सुरेश्वरं। शुक्रं महाभीमनयं पुराणं प्राणात्मकं व्याधिविनाशमूलं। यज्ञात्मकं कामनिवारणं गुरुं भजामि विश्वेश्वरशङ्करं शिवं। वेदागमानामतिमूलदेशं तदुद्भवं भद्रहितं परापरं। कालान्तकं ब्रह्मसनातनप्रियं भजामि शम्भुं गगनादिरूढं। शिवागमं शब्दमयं विभाकरं भास्वत्प्रचण्डानलविग्रहं ग्रहं। ग्रहस्थितं ज्ञानकरं करालं भजामि शम्भुं प्रकृतिस्वरं हरं। छायाकरं योगकरं सुखेन्द्रं मत्तं महामत्तकुलोत्सवाढ्यं। योगेश्वरं योगकलानिधिं विधिं विधानवक्तारमहं भजामि। हेमाचलालङ्कृतशुद्धवेषं वराभयादाननिदानमूलं। भजामि कान्तं वनमालशोभितं चामूलपद्मामलमालिनं कुलं। स्वयं पुराणं पुरुषेश्वरं गुरुं मिथ्याभयाह्लादविभाविनं भजे। भावप्रियं प्रेमकलाधरं शिवं गिरीश्वरं चारुपदारविन्दं। ध्यानप्रियं ज्ञानगभीरयोगं भाग्यास्पदं भाग्यसमं सुलक्षणं। शूलायुधं शूलविभूषिताङ्गं श्रीशङ्करं मोक्षफलं क्रियं भजे। नमो नमो रुद्रगणेभ्य एवं मृत्युञ्जयेभ्यः कुलचञ्चलेभ्यः। शक्तिप्रियेभ्यो विजयादिभूतये शिवाय धन्याय नमो नमस्ते। बाह्यं त्रिशूलं वरसूक्ष्मभावं विशालनेत्रं तनुमध्यगामिनं। महाविपद्दुःखविनाशबीजं प्रज्ञादयाकान्तिकरं भजामि। पुरान्तकं पूर्णशरीरिणं गुरुं स्मरारिमाद्यं निजतर्कमार्गम्। अनादिदेवं दिविदोषघातिनं भजामि पञ्चाक्षरपुण्यसाधनं। दिगम्बरं पद्ममुखं करस्थं स्थितिक्रियायोगनियोजनं भवं। भावात्मकं भद्रशरीरिणं शिवं भजामि पञ्चाननमर्कवर्णं। मायामयं पङ्कजदामकोमलं दिग्व्यापिनं दण्डधरं हरेश्वरं। त्रिपक्षकं त्र्यक्षरबीजभावं त्रिपद्ममूलं त्रिगुणं भजामि। विद्याधरं वेदविधानकार्यं कायागतं नीतनिनादतोषं। नित्यं चतुर्वर्गफलादिमूलं वेदादिसूत्रं प्रणमामि योगम्। वेदान्तवेद्यं कुलशास्त्रवेद्यं क्रियामयं योगस्वधर्मदानं। भक्तेश्वरं भक्तिपरायणं वरं भक्तं महाबुद्धिकरं भजाम्यहं। गतागतं गम्यमगम्यभावं समुल्लसत्कोटिकलावतंसं भावात्मकं भावमयं सुखासुखं भजामि भर्गं प्रथमारुणप्रभम्। बिन्दुस्वरूपं परिवादवादिनं मध्याह्नसूर्यायुतसन्निभं नवं विभूतिदानं निजदानदानं दानात्मकं तं प्रणमामि देवम्। कुम्भापहं शत्रुनिकुम्भघातिनं दैत्यारिमीशं कुलकामिनीशं प्रीत्यान्वितं चिन्त्यमचिन्त्यभावं प्रभाकराह्लादमहं भजामि। त्रिमूर्तिमूलाय जयाय शम्भवे हिताय लोकस्य वपुर्धराय नभो भयाच्छिन्नविघातिने पते नमो नमो विश्वशरीरधारिणे। तपः फलाय प्रकृतिग्रहाय गुणात्मने सिद्धिकराय योगिने नमः प्रसिद्धाय दयातुराय वाञ्छाफलोत्साहविवर्धनाय ते। शिवममरमहान्तं पूर्णयोगाश्रयन्तं धरणिधरकराब्जैर्वर्धमानं त्रिसर्गं विषममरणघातममृत्युपूज्यं जनेशं विधिगणपतिसेव्यं पूजये भावयामि। एतत् स्तोत्रं पठेद् विद्वान् मुनिर्योगपरायणः नित्यं जगन्नाथगुरुं भावयित्वा पुनः पुनः। मणिपूरे वायुनिष्ठो नित्यं स्तोत्रं पठेद्यदि जीवन्मुक्तश्च देहान्ते परं निर्वाणमाप्नुयात्। जीवन्मुक्तश्च देहान्ते परं निर्वाणमाप्नुयात्। श्रीरुद्रयामले उत्तरतन्त्रे रुद्रमृत्युञ्जयस्तोत्रं सम्पूर्णम्। श्रीशिवरक्षास्तोत्रं। श्रीगणेशाय नमः। अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्रीसदाशिवो देवता अनुष्टुप्छन्दः श्रीसदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्तशरणागतवत्सलः ऊरु महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमापुनीयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये। दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते। भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथादिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीयाज्ञवल्क्यप्रोक्तं शिवरक्षास्तोत्रं सम्पूर्णम्। रुद्रमृत्युञ्जयस्तोत्रम्। आनन्दभैरव उवाच। श्रुतं च साधनं पुण्यं महारुद्रस्य सुन्दरी। मणिपूरे प्रकाशं च कथितं ज्ञाननिर्णयम्। अकस्मात् सिद्धिसम्पत्तिं नुतिं वद महाप्रियां। यस्य श्रवणमात्रेण पाठेन योगिनी वशम्। श्री आनन्दभैरवी उवाच। परमानन्ददेवेश योगानामधिपप्रभो। स्तोत्रं रुद्रस्य वक्ष्यामि सारात् सारं परात्परम्। यज्ञात्वा योगिनः सर्वे षट्चक्रपरिभेदकाः। आकाशगामिनः सर्वे स्वर्गमोक्षाभिलाषुकाः। महादेवसमाः सर्वे देवाश्च स्वर्गभोगिनः। सर्वरक्षाकरं स्तोत्रं ये पठन्ति निरन्तरं ते यान्ति ब्रह्मसदनं सिद्धमुख्या महीतले। ॐ भजामि शम्भुं सुखमोक्षहेतुं रुद्रं महाशक्तिसमाकुलाङ्गं। रौद्रात्मकं चारुहिमांशुशेखरं कालं गणेशं सुमुखाय शङ्करम्। मृत्युञ्जयं जीवनरक्षकं परं शिवं परब्रह्मशरीरमङ्गलम्। हिमांशुकोटिच्छविमादधानं भजामि पद्मद्वयमध्यसंस्थितं। सर्वात्मकं कामविनाशमूलं तं चन्द्रचूडं मणिपूरवासिनं। चतुर्भुजं ज्ञानसमुद्रयाढ्यं पाशं मृगाक्षं गुणसूत्रव्याप्तं। धरामयं तेजसमिन्दुकोटिं वायुं जलेशं गगनात्मकं परं। भजामि रुद्रं कुललाकिनीगतं सर्वाङ्गयोगं जयदं सुरेश्वरं। शुक्रं महाभीमनयं पुराणं प्राणात्मकं व्याधिविनाशमूलं। यज्ञात्मकं कामनिवारणं गुरुं भजामि विश्वेश्वरशङ्करं शिवं। वेदागमानामतिमूलदेशं तदुद्भवं भद्रहितं परापरं। कालान्तकं ब्रह्मसनातनप्रियं भजामि शम्भुं गगनादिरूढं। शिवागमं शब्दमयं विभाकरं भास्वत्प्रचण्डानलविग्रहं ग्रहं। ग्रहस्थितं ज्ञानकरं करालं भजामि शम्भुं प्रकृतीश्वरं हरं। छायाकरं योगकरं सुखेन्द्रं मत्तं महामत्तकुलोत्सवाढ्यं। योगेश्वरं योगकलानिधिं विधिं विधानवक्तारमहं भजामि। हेमाचलालङ्कृतशुद्धवेषं वराभयादाननिदानमूलं। भजामि कान्तं वनमालशोभितं चामूलपद्मामलमालिनं कुलं। स्वयं पुराणं पुरुषेश्वरं गुरुं मिथ्याभयाह्लादविभाविनं भजे। भावप्रियं प्रेमकलाधरं शिवं गिरीश्वरं चारुपदारविन्दं। ध्यानप्रियं ज्ञानगभीरयोगं भाग्यास्पदं भाग्यसमं सुलक्षणं। शूलायुधं शूलविभूषिताङ्गं श्रीशङ्करं मोक्षफलं क्रियं भजे। नमो नमो रुद्रगणेभ्य एवं मृत्युञ्जयेभ्यः कुलचञ्चलेभ्यः शक्तिप्रियेभ्यो विजयादिभूतये शिवाय धन्याय नमो नमस्ते। बाह्यं त्रिशूलं वरसूक्ष्मभावं विशालनेत्रं तनुमध्यगामिनं महाविपद्दुःखविनाशबीजं प्रज्ञादयाकान्तिकरं भजामि। पुरान्तकं पूर्णशरीरिणं गुरुं स्मरारिमाद्यं निजतर्कमार्गम् अनादिदेवं दिविदोषघातिनं भजामि पञ्चाक्षरपुण्यसाधनं। दिगम्बरं पद्ममुखं करस्थं स्थितिक्रियायोगनियोजनं भवं भावात्मकं भद्रशरीरिणं शिवं भजामि पञ्चाननमर्कवर्णं। मायामयं पङ्कजदामकोमलं दिग्व्यापिनं दण्डधरं हरेश्वरं त्रिपक्षकं त्र्यक्षरबीजभावं त्रिपद्ममूलं त्रिगुणं भजामि। विद्याधरं वेदविधानकार्यं कायागतं नीतनिनादतोषं नित्यं चतुर्वर्गफलादिमूलं वेदादिसूत्रं प्रणमामि योगं। वेदान्तवेद्यं कुलशास्त्रवेद्यं क्रियामयं योगस्वधर्मदानं भक्तेश्वरं भक्तिपरायणं वरं भक्तं महाबुद्धिकरं भजाम्यहं। गतागतं गम्यमगम्यभावं समुल्लसत्कोटिकलावतंसं भावात्मकं भावमयं सुखासुखं भजामि भर्गं प्रथमारुणप्रभं। बिन्दुस्वरूपं परिवादवादिनं मध्याह्नसूर्यायुतसन्निभं नवं विभूतिदानं निजदानदानं दानात्मकं तं प्रणमामि देवं। कुम्भापहं शत्रुनिकुम्भघातिनं दैत्यारिमीशं कुलकामिनीशं प्रीत्यान्वितं चिन्त्यमचिन्त्यभावं प्रभाकराह्लादमहं भजामि। त्रिमूर्तिमूलाय जयाय शम्भवे हिताय लोकस्य वपुर्धराय नभो भयाच्छिन्नविघातिने पते नमो नमो विश्वशरीरधारिणे। तपः फलाय प्रकृतिग्रहाय गुणात्मने सिद्धिकराय योगिने नमः प्रसिद्धाय दयातुराय वाञ्छाफलोत्साहविवर्धनाय ते। शिवममरमहान्तं पूर्णयोगाश्रयन्तं धरणिधरकराब्जैर्वर्धमानं त्रिसर्गं विषममरणघातममृत्युपूज्यं जनेशं विधिगणपतिसेव्यं पूजये भावयामि। एतत् स्तोत्रं पठेद् विद्वान् मुनिर्योगपरायणः नित्यं जगन्नाथगुरुं भावयित्वा पुनः पुनः। मणिपुरे वायुनिष्ठो नित्यं स्तोत्रं पठेद्यदि। जीवन्मुक्तश्च देहान्ते परं निर्वाणमाप्नुयात्। जीवन्मुक्तश्च देहान्ते परं निर्वाणमाप्नुयात्। श्रीरुद्रयामले उत्तरतन्त्रे रुद्रमृत्युञ्जयस्तोत्रं सम्पूर्णम्। श्रीशिवरक्षाय स्तोत्रम्। श्रीगणेशाय नमः। अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः, श्रीसदाशिवो देवता, अनुष्टुप्छन्दः, श्रीसदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषणः। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंघर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्तशरणागतवत्सलः। ऊरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमापुनीयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथादिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीयाज्ञवल्क्यप्रोक्तं शिवरक्षास्तोत्रं सम्पूर्णम्। रुद्रमृत्युञ्जयस्तोत्रम्। आनन्दभैरव उवाच। श्रुतं च साधनं पुण्यं महारुद्रस्य सुन्दरी मणिपूरे प्रकाशं च कथितं ज्ञाननिर्णयम्। अकस्मात् सिद्धिसम्पत्तिं नुतिं वद महाप्रियां यस्य श्रवणमात्रेण पाठेन योगिनी वशम्। श्री आनन्दभैरवी उवाच। परमानन्ददेवेश योगानामधिपप्रभो स्तोत्रं रुद्रस्य वक्ष्यामि सारात् सारं परात्परम्। यज्ञात्वा योगिनः सर्वे षट्चक्रपरिभेदकाः आकाशगामिनः सर्वे स्वर्गमोक्षाभिलाषुकाः। महादेवसमाः सर्वे देवाश्च स्वर्गभोगिनः। सर्वरक्षाकरं स्तोत्रं ये पठन्ति निरन्तरं ते यान्ति ब्रह्मसदनं सिद्धमुख्या महीतले। ॐ भजामि शम्भुं सुखमोक्षहेतुं रुद्रं महाशक्तिसमाकुलाङ्गं रौद्रात्मकं चारुहिमांशुशेखरं कालं गणेशं सुमुखाय शङ्करम्। मृत्युञ्जयं जीवनरक्षकं परं शिवं परब्रह्मशरीरमङ्गलम्। हिमांशुकोटिच्छविमादधानं भजामि पद्मद्वयमध्यसंस्थितम्। सर्वात्मकं कामविनाशमूलं तं चन्द्रचूडं मणिपूरवासिनं। चतुर्भुजं ज्ञानसमुद्रयाढ्यं पाशं मृगाक्षं गुणसूत्रव्याप्तं। धरामयं तेजसमिन्दुकोटिं वायुं जलेशं गगनात्मकं परं। भजामि रुद्रं कुललाकिनीगतं सर्वाङ्गयोगं जयदं सुरेश्वरं। शुक्रं महाभीमनयं पुराणं प्राणात्मकं व्याधिविनाशमूलं। यज्ञात्मकं कामनिवारणं गुरुं भजामि विश्वेश्वरशङ्करं शिवं। वेदागमानामतिमूलदेशं तदुद्भवं भद्रहितं परापरं। कालान्तकं ब्रह्मसनातनप्रियं भजामि शम्भुं गगनादिरूढं। शिवागमं शब्दमयं विभाकरं भास्वत्प्रचण्डानलविग्रहं ग्रहं। ग्रहस्थितं ज्ञानकरं करालं भजामि शम्भुं प्रकृतीश्वरं हरं। छायाकरं योगकरं सुखेन्द्रं मत्तं महामत्तकुलोत्सवाढ्यं। योगेश्वरं योगकलानिधिं विधिं विधानवक्तारमहं भजामि। हेमाचलालङ्कृतशुद्धवेषं वराभयादाननिदानमूलं। भजामि कान्तं वनमालशोभितं चामूलपद्मामलमालिनं कुलं। स्वयं पुराणं पुरुषेश्वरं गुरुं मिथ्याभयाह्लादविभाविनं भजे। भावप्रियं प्रेमकलाधरं शिवं गिरीश्वरं चारुपदारविन्दं। ध्यानप्रियं ज्ञानगभीरयोगं भाग्यास्पदं भाग्यसमं सुलक्षणं। शूलायुधं शूलविभूषिताङ्गं श्रीशङ्करं मोक्षफलं क्रियं भजे। नमो नमो रुद्रगणेभ्य एवं मृत्युञ्जयेभ्यः कुलचञ्चलेभ्यः। शक्तिप्रियेभ्यो विजयादिभूतये शिवाय धन्याय नमो नमस्ते। बाह्यं त्रिशूलं वरसूक्ष्मभावं विशालनेत्रं तनुमध्यगामिनं। महाविपद्दुःखविनाशबीजं प्रज्ञादयाकान्तिकरं भजामि। पुरान्तकं पूर्णशरीरिणं गुरुं स्मरारिमाद्यं निजतर्कमार्गम्। अनादिदेवं दिविदोषघातिनं भजामि पञ्चाक्षरपुण्यसाधनं। दिगम्बरं पद्ममुखं करस्थं स्थितिक्रियायोगनियोजनं भवं। भावात्मकं भद्रशरीरिणं शिवं भजामि पञ्चाननमर्कवर्णं। मायामयं पङ्कजदामकोमलं दिग्व्यापिनं दण्डधरं हरेश्वरं। त्रिपक्षकं त्र्यक्षरबीजभावं त्रिपद्ममूलं त्रिगुणं भजामि। विद्याधरं वेदविधानकार्यं कायागतं नीतनिनादतोषं। नित्यं चतुर्वर्गफलादिमूलं वेदादिश्रोत्रं प्रणमामि योगम्। वेदान्तवेद्यं कुलशास्त्रवेद्यं क्रियामयं योगस्वधर्मदानं। भक्तेश्वरं भक्तिपरायणं वरं भक्तं महाबुद्धिकरं भजाम्यहम्। गतागतं गम्यमगम्यभावं समुल्लसत्कोटिकलावतंसं भावात्मकं भावमयं सुखासुखं भजामि भर्गं प्रथमारुणप्रभम्। बिन्दुस्वरूपं परिवादवादिनं मध्याह्नसूर्यायुतसन्निभं नवं विभूतिदानं निजदानदानं दानात्मकं तं प्रणमामि देवम्। कुम्भापहं शत्रुनिकुम्भघातिनं दैत्यारिमीशं कुलकामिनीशं प्रीत्यान्वितं चिन्त्यमचिन्त्यभावं प्रभाकराह्लादमहं भजामि। त्रिमूर्तिमूलाय जयाय शम्भवे हिताय लोकस्य वपुर्धराय नभो भयाच्छिन्नविघातिने पते नमो नमो विश्वशरीरधारिणे। तपः फलाय प्रकृतिग्रहाय गुणात्मने सिद्धिकराय योगिने नमः प्रसिद्धाय दयातुराय वाञ्छाफलोत्साहविवर्धनाय ते। शिवममरमहान्तं पूर्णयोगाश्रयन्तं धरणिधरकराब्जैर्वर्धमानं त्रिसर्गं विषममरणघातममृत्युपूज्यं जनेशं विधिगणपतिसेव्यं पूजये भावयामि। एतत् स्तोत्रं पठेद् विद्वान् मुनिर्योगपरायणः नित्यं जगन्नाथगुरुं भावयित्वा पुनः पुनः। मणिपूरे वायुनिष्ठो नित्यं स्तोत्रं पठेद्यदि जीवन्मुक्तश्च देहान्ते परं निर्वाणमाप्नुयात्। जीवन्मुक्तश्च देहान्ते परं निर्वाणमाप्नुयात्। श्रीरुद्रयामले उत्तरतन्त्रे रुद्रमृत्युञ्जयस्तोत्रं सम्पूर्णम्। श्रीशिवरक्षास्तोत्रं। श्रीगणेशाय नमः। अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्रीसदाशिवो देवता अनुष्टुप्छन्दः श्रीसदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंघर्ता करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्तशरणागतवत्सलः। ऊरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमापुनीयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथादिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीयाज्ञवल्क्यप्रोक्तं शिवरक्षास्तोत्रं सम्पूर्णम्। रुद्रमृत्युञ्जयस्तोत्रम्। आनन्दभैरव उवाच। श्रुतं च साधनं पुण्यं महारुद्रस्य सुन्दरी मणिपूरे प्रकाशं च कथितं ज्ञाननिर्णयम्। अकस्मात् सिद्धिसम्पत्तिं नुतिं वद महाप्रियां यस्य श्रवणमात्रेण पाठेन योगिनी वशम्। श्री आनन्दभैरवी उवाच। परमानन्ददेवेश योगानामधिपप्रभो स्तोत्रं रुद्रस्य वक्ष्यामि सारात् सारं परात्परम्। यज्ञात्वा योगिनः सर्वे षट्चक्रपरिभेदकाः आकाशगामिनः सर्वे स्वर्गमोक्षाभिलाषुकाः। महादेवसमाः सर्वे देवाश्च स्वर्गभोगिनः। सर्वरक्षाकरं स्तोत्रं ये पठन्ति निरन्तरं ते यान्ति ब्रह्मसदनं सिद्धमुख्या महीतले। ॐ भजामि शम्भुं सुखमोक्षहेतुं रुद्रं महाशक्तिसमाकुलाङ्गं रौद्रात्मकं चारुहिमांशुशेखरं कालं गणेशं सुमुखाय शङ्करम्। मृत्युञ्जयं जीवनरक्षकं परं शिवं परब्रह्मशरीरमङ्गलम्। हिमांशुकोटिच्छविमादधानं भजामि पद्मद्वयमध्यसंस्थितं। सर्वात्मकं कामविनाशमूलं तं चन्द्रचूडं मणिपूरवासिनं। चतुर्भुजं ज्ञानसमुद्रयाढ्यं पाशं मृगाक्षं गुणसूत्रव्याप्तं। धरामयं तेजसमिन्दुकोटिं वायुं जलेशं गगनात्मकं परं। भजामि रुद्रं कुललाकिनीगतं सर्वाङ्गयोगं जयदं सुरेश्वरं। शुक्रं महाभीमनयं पुराणं प्राणात्मकं व्याधिविनाशमूलं। यज्ञात्मकं कामनिवारणं गुरुं भजामि विश्वेश्वरशङ्करं शिवं। वेदागमानामतिमूलदेशं तदुद्भवं भद्रहितं परापरं। कालान्तकं ब्रह्मसनातनप्रियं भजामि शम्भुं गगनादिरूढं। शिवागमं शब्दमयं विभाकरं भास्वत्प्रचण्डानलविग्रहं ग्रहं। ग्रहस्थितं ज्ञानकरं करालं भजामि शम्भुं प्रकृतीश्वरं हरं। छायाकरं योगकरं सुखेन्द्रं मत्तं महामत्तकुलोत्सवाढ्यं। योगेश्वरं योगकलानिधिं विधिं विधानवक्तारमहं भजामि। हेमाचलालङ्कृतशुद्धवेषं वराभयादाननिदानमूलं भजामि कान्तं वनमालशोभितं चामूलपद्मामलमालिनं कुलम्। स्वयं पुराणं पुरुषेश्वरं गुरुं मिथ्याभयाह्लादविभाविनं भजे। भावप्रियं प्रेमकलाधरं शिवं गिरीश्वरं चारुपदारविन्दं ध्यानप्रियं ज्ञानगभीरयोगं भाग्यास्पदं भाग्यसमं सुलक्षणं शूलायुधं शूलविभूषिताङ्गं श्रीशङ्करं मोक्षफलं क्रियं भजे। नमो नमो रुद्रगणेभ्य एवं मृत्युञ्जयेभ्यः कुलचञ्चलेभ्यः शक्तिप्रियेभ्यो विजयादिभूतये शिवाय धन्याय नमो नमस्ते। बाह्यं त्रिशूलं वरसूक्ष्मभावं विशालनेत्रं तनुमध्यगामिनं महाविपद्दुःखविनाशबीजं प्रज्ञादयाकान्तिकरं भजामि। पुरान्तकं पूर्णशरीरिणं गुरुं स्मरारिमाद्यं निजतर्कमार्गम् अनादिदेवं दिविदोषघातिनं भजामि पञ्चाक्षरपुण्यसाधनं। दिगम्बरं पद्ममुखं करस्थं स्थितिक्रियायोगनियोजनं भवं भावात्मकं भद्रशरीरिणं शिवं भजामि पञ्चाननमर्कवर्णं। मायामयं पङ्कजदामकोमलं दिग्व्यापिनं दण्डधरं हरेश्वरं त्रिपक्षकं त्र्यक्षरबीजभावं त्रिपद्ममूलं त्रिगुणं भजामि। विद्याधरं वेदविधानकार्यं कायागतं नीतनिनादतोषं नित्यं चतुर्वर्गफलादिमूलं वेदादिसूत्रं प्रणमामि योगं। वेदान्तवेद्यं कुलशास्त्रवेद्यं क्रियामयं योगस्वधर्मदानं भक्तेश्वरं भक्तिपरायणं वरं भक्तं महाबुद्धिकरं भजाम्यहं। गतागतं गम्यमगम्यभावं समुल्लसत्कोटिकलावतंसं भावात्मकं भावमयं सुखासुखं भजामि भर्गं प्रथमारुणप्रभं। बिन्दुस्वरूपं परिवादवादिनं मध्याह्नसूर्यायुतसन्निभं नवं विभूतिदानं निजदानदानं दानात्मकं तं प्रणमामि देवं। कुम्भापहं शत्रुनिकुम्भघातिनं दैत्यारिमीशं कुलकामिनीशं प्रीत्यान्वितं चिन्त्यमचिन्त्यभावं प्रभाकराह्लादमहं भजामि। त्रिमूर्तिमूलाय जयाय शम्भवे हिताय लोकस्य वपुर्धराय नभो भयाच्छिन्नविघातिने पते नमो नमो विश्वशरीरधारिणे। तपः फलाय प्रकृतिग्रहाय गुणात्मने सिद्धिकराय योगिने नमः प्रसिद्धाय दयातुराय वाञ्छाफलोत्साहविवर्धनाय ते। शिवममरमहान्तं पूर्णयोगाश्रयन्तं धरणिधरकराब्जैर्वर्धमानं त्रिसर्गं विषममरणघातममृत्युपूज्यं जनेशं विधिगणपतिसेव्यं पूजये भावयामि। एतत् स्तोत्रं पठेद् विद्वान् मुनिर्योगपरायणः नित्यं जगन्नाथगुरुं भावयित्वा पुनः पुनः। मणिपुरे वायुनिष्ठो नित्यं स्तोत्रं पठेद्यदि जीवन्मुक्तश्च देहान्ते परं निर्वाणमाप्नुयात्। जीवन्मुक्तश्च देहान्ते परं निर्वाणमाप्नुयात्। श्रीरुद्रयामले उत्तरतन्त्रे रुद्रमृत्युञ्जयस्तोत्रं सम्पूर्णम्। श्रीशिवरक्षाय स्तोत्रम्। श्रीगणेशाय नमः। अस्य श्रीशिवरक्षाय स्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः, श्रीसदाशिवो देवता, अनुष्टुप्छन्दः, श्रीसदाशिवप्रीत्यर्थं शिवरक्षा स्तोत्रजपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषणः। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंघर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्तशरणागतवत्सलः। ऊरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमापुनीयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथादिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीयाज्ञवल्क्यप्रोक्तं शिवरक्षास्तोत्रं सम्पूर्णम्।